ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಪ್ರಸನ್ನ ಗಣಪತಿ ದೇವರು ಗಣಪತಿ ದೇವರ ಒಂದು ರೂಪ. ಪ್ರಸನ್ನ ಗಣಪತಿ ದೇವರ ಈ ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳೋದ್ರಿಂದ ಇಷ್ಟಾರ್ಥ ಸಿದ್ಧಿ ಆಗ್ತದೆ, ಕಾರ್ಯಸಿದ್ಧಿ ಆಗ್ತದೆ. ವಿಘ್ನಗಳು ಸಂಕಷ್ಟಗಳು ನಾಶವಾಗಿ ಜೀವನದಲ್ಲಿ ಪ್ರಸನ್ನತೆ, ಸುಖಶಾಂತಿ, ಸಮೃದ್ಧಿ ನೆಲೆಸ್ತದೆ. ಋಣದಿಂದ ಮುಕ್ತಿ ಸಿಗ್ತದೆ, ಅಕಾಲ ಮೃತ್ಯು ಭಯ ನಾಶವಾಗ್ತದೆ ಮತ್ತು ಆರೋಗ್ಯ ರಕ್ಷಣೆ ಆಗ್ತದೆ. ಪ್ರಸನ್ನ ಗಣಪತಿ ರೂಪದಲ್ಲಿ ಗಣಪತಿ ದೇವರು ಕೆಂಪು ಬಣ್ಣವನ್ನು ಹೊಂದಿದ್ದಾರೆ ಮತ್ತು ಕೆಂಪು ಬಣ್ಣದ ಆಭರಣಗಳನ್ನು ಕೂಡ ಧರಿಸಿದ್ದಾರೆ. ಈ ರೂಪದಲ್ಲಿ ದೇವರಿಗೆ 4 ಕೈಗಳಿವೆ. 4 ಕೈಗಳಲ್ಲಿ ಕೆಳಗಿನ 2 ಕೈಗಳು ವರದ ಮುದ್ರೆ ಹಾಗೂ ಅಭಯ ಮುದ್ರೆಯನ್ನು ಹಿಡಿದುಕೊಂಡಿವೆ ಮತ್ತು ಮೇಲಿನ 2 ಕೈಗಳು ಪಾಶ ಮತ್ತು ಅಂಕುಶವನ್ನು ಹಿಡಿದುಕೊಂಡಿವೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಇದು ಪುಷ್ಯಮಾಸದ ಯಾವ ಪಕ್ಷದ ಷಷ್ಠಿ ಅಂತ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಎ ಶುಕ್ಲ ಪಕ್ಷ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಲಕ್ಷ್ಮಿ. ಲಕ್ಷ್ಮಿಯವರೇ ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಗಣಪತಿ ದೇವರು ನಮ್ಮ ಶರೀರದ ಯಾವ ಚಕ್ರದಲ್ಲಿ ನೆಲೆಸಿದ್ದಾರೆ? ಎ ಮೂಲಾಧಾರ, ಬಿ ಸ್ವಾಧಿಷ್ಠಾನ, ಸಿ ಮಣಿಪುರ, ಡಿ ವಿಶುದ್ಧಿ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಪ್ರಸನ್ನ ಗಣಪತಿ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಜೈ ಪ್ರಸನ್ನ ಗಣಪತಿ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ಸೃಷ್ಟ್ಯಾದೌ ಬ್ರಹ್ಮಣ ಸಮ್ಯಕ್ ಪೂಜಿತಾ ಫಲಸಿದ್ಧಯೇ ಸದೈವ ಪಾರ್ವತಿ ಪುತ್ರ ಋಣನಾಶಂ ಕರೋತು ಮೇ. ಸೃಷ್ಟ್ಯಾದೌ ಬ್ರಹ್ಮಣ ಸಮ್ಯಕ್ ಪೂಜಿತಾ ಫಲಸಿದ್ಧಯೇ ಸದೈವ ಪಾರ್ವತಿ ಪುತ್ರ ಋಣನಾಶಂ ಕರೋತು ಮೇ. ಸೃಷ್ಟ್ಯಾದೌ ಬ್ರಹ್ಮಣ ಸಮ್ಯಕ್ ಪೂಜಿತಾ ಫಲಸಿದ್ಧಯೇ ಸದೈವ ಪಾರ್ವತಿ ಪುತ್ರ ಋಣನಾಶಂ ಕರೋತು ಮೇ. ಸೃಷ್ಟ್ಯಾದೌ ಬ್ರಹ್ಮಣ ಸಮ್ಯಕ್ ಪೂಜಿತಾ ಫಲಸಿದ್ಧಯೇ ಸದೈವ ಪಾರ್ವತಿ ಪುತ್ರ ಋಣನಾಶಂ ಕರೋತು ಮೇ. ಸೃಷ್ಟ್ಯಾದೌ ಬ್ರಹ್ಮಣ ಸಮ್ಯಕ್ ಪೂಜಿತಾ ಫಲಸಿದ್ಧಯೇ ಸದೈವ ಪಾರ್ವತಿ ಪುತ್ರ ಋಣನಾಶಂ ಕರೋತು ಮೇ. ಸೃಷ್ಟ್ಯಾದೌ ಬ್ರಹ್ಮಣ ಸಮ್ಯಕ್ ಪೂಜಿತಾ ಫಲಸಿದ್ಧಯೇ ಸದೈವ ಪಾರ್ವತಿ ಪುತ್ರ ಋಣನಾಶಂ ಕರೋತು ಮೇ. ಸೃಷ್ಟ್ಯಾದೌ ಬ್ರಹ್ಮಣ ಸಮ್ಯಕ್ ಪೂಜಿತಾ ಫಲಸಿದ್ಧಯೇ ಸದೈವ ಪಾರ್ವತಿ ಪುತ್ರ ಋಣನಾಶಂ ಕರೋತು ಮೇ. ಸೃಷ್ಟ್ಯಾದೌ ಬ್ರಹ್ಮಣ ಸಮ್ಯಕ್ ಪೂಜಿತಾ ಫಲಸಿದ್ಧಯೇ ಸದೈವ ಪಾರ್ವತಿ ಪುತ್ರ ಋಣನಾಶಂ ಕರೋತು ಮೇ. ಸೃಷ್ಟ್ಯಾದೌ ಬ್ರಹ್ಮಣ ಸಮ್ಯಕ್ ಪೂಜಿತಾ ಫಲಸಿದ್ಧಯೇ ಸದೈವ ಪಾರ್ವತಿ ಪುತ್ರ ಋಣನಾಶಂ ಕರೋತು ಮೇ. ಸೃಷ್ಟ್ಯಾದೌ ಬ್ರಹ್ಮಣ ಸಮ್ಯಕ್ ಪೂಜಿತಾ ಫಲಸಿದ್ಧಯೇ ಸದೈವ ಪಾರ್ವತಿ ಪುತ್ರ ಋಣನಾಶಂ ಕರೋತು ಮೇ. ಸೃಷ್ಟ್ಯಾದೌ ಬ್ರಹ್ಮಣ ಸಮ್ಯಕ್ ಪೂಜಿತಾ ಫಲಸಿದ್ಧಯೇ ಸದೈವ ಪಾರ್ವತಿ ಪುತ್ರ ಋಣನಾಶಂ ಕರೋತು ಮೇ. ಸೃಷ್ಟ್ಯಾದೌ ಬ್ರಹ್ಮಣ ಸಮ್ಯಕ್ ಪೂಜಿತಾ ಫಲಸಿದ್ಧಯೇ ಸದೈವ ಪಾರ್ವತಿ ಪುತ್ರ ಋಣನಾಶಂ ಕರೋತು ಮೇ. ಸೃಷ್ಟ್ಯಾದೌ ಬ್ರಹ್ಮಣ ಸಮ್ಯಕ್ ಪೂಜಿತಾ ಫಲಸಿದ್ಧಯೇ ಸದೈವ ಪಾರ್ವತಿ ಪುತ್ರ ಋಣನಾಶಂ ಕರೋತು ಮೇ. ಸೃಷ್ಟ್ಯಾದೌ ಬ್ರಹ್ಮಣ ಸಮ್ಯಕ್ ಪೂಜಿತಾ ಫಲಸಿದ್ಧಯೇ ಸದೈವ ಪಾರ್ವತಿ ಪುತ್ರ ಋಣನಾಶಂ ಕರೋತು ಮೇ. ಸೃಷ್ಟ್ಯಾದೌ ಬ್ರಹ್ಮಣ ಸಮ್ಯಕ್ ಪೂಜಿತಾ ಫಲಸಿದ್ಧಯೇ। सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वती पुत्रा ಋಣನಾಶಂ ಕರೋತು ಮೇ. ಧನ್ಯವಾದಗಳು.